दधाना करपदमाभ्यामक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठान स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां। पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ। पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो। अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी। श्रीदेव्युवाच नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखे। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओङ्कारो मे शिरः पातु हीङ्कारो वदनेवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु। बुद्धिं विनाशय पादोतु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेद्ध्रुवम् अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यते। दधाना करपदमाभ्यामक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठान स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां।
पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम् नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम् त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलो पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी श्रीदेव्युवाच नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात् कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखे धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओङ्कारो मे शिरः पातु हीङ्कारो वदनेवतु बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु बुद्धिं विनाशय पादोतु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात् यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धार्येध्यस्तु कण्ठे वा दक्षिणे भुजे षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेद्ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते दधाना करपद्माभ्यामक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठान् स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम् नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि
भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी। श्रीदेव्युवाच नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखे धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओङ्कारो मे शिरः पातु हीङ्कारो वदनेवतु बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु बुद्धिं विनाशय पादोतु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धार्येध्यस्तु कण्ठे वा दक्षिणे भुजे षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेत् ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते। दधाना करपद्माभ्या मक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठान स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी।
श्रीदेव्युवाच नमस्ते संभवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात्। कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुद्दिष्टं देवता बगलामुखे। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओङ्कारो मे शिरः पातु हीङ्कारो वदनेवतु। बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम्। उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु। बुद्धिं विनाशय पादोतु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु। इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात्। यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः। वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धार्येध्यस्तु कण्ठे वा दक्षिणे भुजे। षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेद् ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते। दधाना करपद्माभ्यामक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठान् स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां। पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ। पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो। अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी। श्रीदेव्युवाच नमस्ते संभवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद। श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात्। कवचस्य च देवेशि महामाया प्रभावतः
पङ्क्तिः छन्दः समुत्तिष्ठम् देवता बगलामुखे धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओङ्कारो मे शिरः पातु हीङ्कारो वदनेवतु बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु बुद्धिं विनाशय पादोतु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात् यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धार्येध्यस्तु कण्ठे वा दक्षिणे भुजे षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेत् ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते दधाना करपद्माभ्यामक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठान स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी श्रीदेव्युवाच नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात् कवचस्य च देवेशि महामाया प्रभावतः पङ्क्तिः छन्दः समुत्तिष्ठं देवता बगलामुखे धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओङ्कारो मे शिरः पातु हीङ्कारो वदनेवतु बगलामुखी दौर्युग्मं कण्ठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेते सदा मम
जिह्वां कीलय मे मातर् बगला सर्वसदावतु बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात् यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कंठे वा दक्षिणे भुजे षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेद् ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते दधाना करपद्माभ्या मक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठान् स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी श्रीदेव्युवाच नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात् कवचस्य च देवेशि महामाया प्रभावतः पंक्तिः छन्दः समुद्दिष्टं देवता बगलामुखे धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओंकारो मे शिरः पातु हींकारो वदनेवतु बगलामुखी दौर्युग्मं कंठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु बुद्धिं विनाशय पादौ तु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात् यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं
हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कंठे वा दक्षिणे भुजे षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेद् ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते दधाना करपद्माभ्या मक्षमाला कमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमाला कमण्डलोधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठान् स्थितां द्वितीय दुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वां हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वां हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम् त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रो अधरो च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नवो गृहो च पादयो अङ्गप्रत्यङ्ग सततं पातु ब्रह्मचारिणी श्रीदेव्युवाच नमस्ते सम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्युतं सर्व मधूनां कवचं वद श्रीशिव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं यस्य स्मरणमात्रेण रिपुः स्तम्भो भवेच्छणात् कवचस्य च देवेशि महामाया प्रभावतः पंक्तिः छन्दः समुद्दिष्टं देवता बगलामुखे धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओंकारो मे शिरः पातु हींकारो वदनेवतु बगलामुखी दौर्युग्मं कंठे सर्वदावतु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेते सदा मम जिह्वां कीलय मे मातर् बगला सर्वसदावतु बुद्धिं विनाशय पादोतु ह्लीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवी कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेच्छणात् यद् धृत्वा विविधा दैत्या वासवेन हतः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते कामः सर्वजगज्जयी लिखित्वा धारयेद्यस्तु कंठे वा दक्षिणे भुजे षड्कर्मसिद्धिस्तस्यासु मम तुल्यो भवेद् ध्रुवम् अज्ञात्वा कवचं देवे तस्य मन्त्रो न सिद्ध्यते।